गुरुभ्यो नमः हरिः ओम् ओम देवीं राजमजयन्तमेवास्तां विश्वरूपां प्रसवो वदन्ति सा नो इन्द्रैर्जमोर्जन्तुहानाथेर्वाकस्मानवधुष्वरयितु अयं मुहूर्तस्मुहूर्तवस्तु यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयो संस्मरणात्मकां सर्वतो जयमङ्गलं तदेव रत्नं सुदं तदेव रारामं सुन्दरं तदेव विद्यापरं दैवतं तदेव लक्ष्मीपदेन्द्रियं स्मरामि यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः ततो श्रीर्जयोर्भूतभवानी धर्मधर्मा हृदयधर कल्याणभाजं यत्प्रदायते पुरुषस्तमजनित्यं प्रजां शरणं हरिं सर्वरासर्वकार्येषु नास्ति तेषां मङ्गलं येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषां तेस्तेषां कृतस्तेषां पराभवः येषामिन्दीदर्श्या महोदयस्त्वजनाग्रहः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सुमुखश्चे ग्रन्थश्च कपिलो हरिकर्णकः लम्बोदरश्च विघ्नविघ्नराजोगणाधिपः धूमकेतगणाध्यक्षः फालनिन्द्रोगणानः वक्रतुण्डश्वरवकरणमहेनं प्रस्कन्दपूर्वजः षोडशैनां नामानि यः पठेत् शृणुयादपि विद्यारम्भे गाहे यत्प्रवेशे यद्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्वासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीजन्यगर्भाभ्यां नमः प्रियवृन्दराभ्यां नमः अरुन्धरेभ्याभ्यां नमः श्रीसीतारामाभ्यां नमः सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः मातुदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव आचम्या ओम गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः ओम पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः वरयुद्धाय नमः ओम पुरुषोत्तमाय नमः दोक्षाय नमः नारसिंहाय नमः अश्विनाय नमः जनार्दनाय नमः ओम उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः कृष्णन्दभूतशाखाः एते भूतभरकाः एतेषां विरोधेन ब्रह्मकर्मसमारभे शुभाभिषयाप्तञ्च शुभे शुभे मुहूर्ते अत्र पृथिव्यां जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोदक्षिणदिग्भागे श्रीशैलस्य वायव्यो प्रदेशे कृष्णागोदावर्योर्मध्यदेशे श्रीभुवनेश्वरीदेवालये संस्कृतेवराब्राह्मणः हरिहरसन्निधौ ब्रह्मणः द्वितीयवराब्धे श्वेतवराहकल्पे वैवस्वतन्मन्त्रे कलियुगे प्रथमपादे स्मृत्वान् व्यावहारिकचान्द्रमाणिनस्वस्ति श्रीप्लवनाम संवत्सरे दक्षिणायने हेमन्ततो पौष्यमासे शुक्लपक्षे पंचम्यां भृगुवासरे शुभनक्षत्रे शुभयोगे शुभकरणे विशेषप्रतिष्ठायां शुभतिथौ अस्मिन् देशे स्थितानां ब्राह्मणानि सर्ववर्णानां सर्वेषां भक्तजनानां च सर्वोपद्रवशान्त्यर्थं राजराष्ट्रग्रामयजमानाचार्य साचकभद्रागाभिवृद्ध्यर्थं नानागोत्राणां नानायमानानां क्षेमस्थैर्यधैर्य वीर्य अभय आयुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थं कौण्डिन्यगोत्रोध्वस्य गङ्गाधराजनाक्षरुणाधीस्या धर्मोज्ञा लिकानिगनाधीयायाः सर्वस्य हरितगोत्रोध्वस्य वेङ्कटेश्वरशर्वनाधीस्या धर्मोज्ञा पुष्पदानाधीयायाः सर्वस्य श्रीरस्यगोत्रोध्वस्य बाबाराम शर्वनाधीस्या धर्मोज्ञा तारानाधीयायाः सर्वस्य असुरगोत्रोद्भवस्य चक्रवर्णाधीस्या धर्मोज्ञा चन्द्रानाधीयायाः सर्वस्य पुरुषगोत्रोध्वस्य चन्द्रशेखररावनाधीस्या धर्मोज्ञा ऐवामिनामधीयायाः सकलम्बस्य असुरगोत्रोध्वस्य गिरिधरनामधीस्या धर्मज्ञा राधिकानामधीयायाः सकलम्बस्य जगदग्निगोत्रोध्वस्य माधवरावनामधीस्या धर्मज्ञा माधवीनामधीयायाः सकलम्बस्य नौलिमहर्षिगोत्रोध्वस्य चन्द्रशेखरनामधीस्या धर्मज्ञा विजयलक्ष्मीनामधीयायाः सकलम्बस्य सुवर्णसगोत्रोध्वस्य सारङ्गधारनामधीस्या धर्मज्ञा चन्द्रकलानामधीयायाः सकलम्बस्य
पवनमहर्षिगोत्रोद्भवस्य वीरेशलिङ्गं नामधेयस्य धर्मज्ञा वीरलक्ष्मीनामधेयायाः सर्वधर्मस्य रुद्रगोत्रोद्भवस्य चन्द्ररावनामधेयस्य धर्मज्ञा लक्ष्मीनामधेयायाः सर्वधर्मस्य पशुनृगोत्रोद्भवस्य सत्यनारायणामधेयस्य धर्मज्ञा श्रीशानामधेयायाः सर्वधर्मस्य पशुनृगोत्रोद्भवस्य नवीनामधेयस्य धर्मज्ञा सौजन्यानामधेयायाः सर्वधर्मस्य आश्विवशगोत्रोद्भवस्य श्यामलानाम् आश्विवशगोत्रवती नाम श्यामलानामधेयवती सपुत्रस्य तेजानामधेयस्य अनवशगोत्रोद्भवस्य प्रशान्तामधेयस्य धर्मज्ञा तन्मयनामधेयायाः सर्वधर्मस्य कौण्डिन्यगोत्रोद्भवस्य वेणुमाधवनामधेयस्य धर्मज्ञा तेजानामधेयायाः सर्वधर्मस्य येठेभ्रान्तगोत्रोद्भवस्य तुलजारामनामधेयस्य धर्मज्ञा नामधेयायाः सर्वधर्मस्य निरग्रगोत्रोद्भवस्य श्रीनिवासनामधेयस्य धर्मज्ञा लक्ष्मीनामधेयायाः सर्वधर्मस्य श्रीशैलगोत्रोद्भवस्य नागेश्वरनामधेयस्य धर्मज्ञा सन्तोषनामधेयायाः सर्वधर्मस्य गौरवण्यगोत्रोद्भवस्य पुरुषोत्तमनामधेयस्य धर्मज्ञा वीरामधेयायाः सर्वधर्मस्य चन्द्रगोत्रोद्भवस्य विक्रमनामधेयस्य धर्मज्ञा अमल्यानामधेयायाः सर्वधर्मस्य कौण्डिन्यगोत्रोद्भवस्य राधाकृष्णशर्मनामधेयस्य धर्मज्ञा स्वरूपनामधेयायाः सर्वधर्मस्य मुङ्गिलगोत्रोद्भवस्य इलयनामधेयस्य धर्मज्ञा राजेश्वरीनामधेयायाः सर्वधर्मस्य आरविलिगोत्रोद्भवस्य वेङ्कटरामारावनामधेयस्य धर्मज्ञा रेखानामधेयायाः सर्वधर्मस्य अपावद्गोत्रोद्भवस्य वीरुनायकनामधेयस्य धर्मज्ञा रमादेवीनामधेयायाः सर्वधर्मस्य प्रसन्नगोत्रोद्भवस्य नरसेनामधेयस्य धर्मज्ञा स्वरूपानामधेयायाः सर्वधर्मस्य नेपालगोत्रोद्भवस्य प्रभाकररावनामधेयस्य धर्मज्ञा सरस्वतीनामधेयायाः सर्वधर्मस्य प्रसन्नगोत्रोद्भवस्य विश्वजिनयनामधेयस्य धर्मज्ञा मञ्जुलानामधेयायाः सर्वधर्मस्य पक्षपालगोत्रोद्भवस्य रण्यनामधेयस्य धर्मज्ञा सन्ध्यारायणामधेयायाः सर्वधर्मस्य भृगुमहर्षिगोत्रोद्भवस्य सुरेन्द्रनामधेयस्य धर्मज्ञा पद्मानामधेयायाः सर्वधर्मस्य भरतनादिगोत्रोद्भवस्य श्रीकृष्णमोहननामधेयस्य धर्मज्ञा सौजन्यानामधेयायाः सर्वधर्मस्य तोरकलगोत्रोद्भवस्य वेणुगोपालनामधेयस्य धर्मज्ञा प्रियाङ्कानामधेयायाः सर्वधर्मस्य श्रीवत्सगोत्रोद्भवस्य बाबरामशर्मनामधेयस्य असुरगोत्रोद्भवस्य मोहननामधेयस्य धर्मज्ञा रविनामधेयायाः सकुटुम्बस्य शनगरगोत्रोद्भवस्य श्रीधरनामधेयस्य धर्मज्ञा राजलक्ष्मीनामधेयायाः सर्वधर्मस्य जलगरगोत्रोद्भवस्य सुधाकरनामधेयस्य धर्मज्ञा विनोदादेवीनामधेयायाः सर्वधर्मस्य अक्षन्तरगोत्रोद्भवस्य अनिलकुमारनामधेयस्य धर्मज्ञा स्वप्नानामधेयायाः सर्वधर्मस्य वेदवाकरगोत्रोद्भवस्य रवीन्द्रनामधेयस्य धर्मज्ञा श्रीधरनामधेयायाः सर्वधर्मस्य दीर्घशेखरगोत्रोद्भवस्य रविकुमारनामधेयस्य धर्मज्ञा ज्योतिनामधेयायाः सर्वधर्मस्य जलगरगोत्रोद्भवस्य महेन्द्रनामधेयस्य धर्मज्ञा मारुतिनामधेयायाः सर्वधर्मस्य वसुनगोत्रोद्भवस्य प्रवीणकुमारनामधेयस्य धर्मज्ञा सुजितानामधेयायाः सर्वधर्मस्य कुमारगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य धर्मज्ञा लक्ष्मीनामधेयायाः सर्वधर्मस्य इन्दुगोत्रोद्भवस्य कोण्डकनामधेयस्य धर्मज्ञा शैलजानामधेयायाः सर्वधर्मस्य उच्छकुलगोत्रोद्भवस्य राजेश्वरनामधेयस्य धर्मज्ञा रवनामधेयायाः सर्वधर्मस्य यादवगोत्रोद्भवस्य वंशीधरनामधेयस्य धर्मज्ञा अनितानामधेयायाः सर्वधर्मस्य उपकुलगोत्रोद्भवस्य रामनामधेयस्य धर्मज्ञा सरितानामधेयायाः सकुटुम्बस्य वसुगोत्रोद्भवस्य लक्ष्मीनरसेनामधेयस्य धर्मज्ञा पद्मानामधेयायाः सर्वधर्मस्य कौण्डिन्यगोत्रोद्भवस्य श्रवणकुमारनामधेयस्य धर्मज्ञा सुनितानामधेयायाः सर्वधर्मस्य आत्रेयगोत्रोद्भवस्य श्रीनिवासरावशर्मनामधेयस्य धर्मज्ञा कल्याणनामधेयायाः सर्वधर्मस्य पुण्यबालगोत्रोद्भवस्य भूमिरेड्डिनामधेयस्य धर्मज्ञा श्रवन्तिनामधेयायाः सर्वधर्मस्य शिवगोत्रोद्भवस्य सुगन्धनामधेयस्य धर्मज्ञा अनितानामधेयायाः सर्वधर्मस्य श्रीवत्सगोत्रोद्भवस्य मोहनरावनामधेयस्य धर्मज्ञा शोभारायणामधेयायाः सर्वधर्मस्य कौण्डिन्यगोत्रोद्भवस्य श्रीनिवासशर्मनामधेयस्य धर्मज्ञा रमादेवीनामधेयायाः सर्वधर्मस्य काशीवशगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य धर्मज्ञा सन्तोषनामधेयायाः सर्वधर्मस्य भिक्षुषिगोत्रोद्भवस्य प्रवीणकुमारनामधेयस्य धर्मज्ञा पूर्णिमानामधेयायाः सर्वधर्मस्य पुनर्दशरगोत्रोद्भवस्य कृष्णमूर्तिनामधेयस्य धर्मज्ञा कन्याकुमारनामधेयायाः सर्वधर्मस्य अक्षयऋषिगोत्रोद्भवस्य वीरुनामधेयस्य धर्मज्ञा सवदानामधेयायाः सर्वधर्मस्य मौद्गल्यषगोत्रोद्भवस्य सूर्यनारायणशर्मनामधेयस्य धर्मज्ञा सुभलक्ष्मीनामधेयायाः सर्वधर्मस्य अक्षयऋषिगोत्रोद्भवस्य सनत्कुमारनामधेयस्य धर्मज्ञा ज्योत्स्नानामधेयायाः सर्वधर्मस्य अक्षयऋषिगोत्रोद्भवस्य प्रवीणनामधेयस्य धर्मज्ञा नीरजानामधेयायाः सर्वधर्मस्य व्यासमहर्षिगोत्रोद्भवस्य वेङ्कटेश्वर
श्रवणामधीस्या धर्मज्ञा गजनिनामधीयायाः सर्वमस्या हरस्य गोत्रोधस्य नागप्रभाकरशास्त्रनामधीस्या धर्मज्ञा कविदानामधीयायाः सर्वमस्या पामुलगोत्रोधस्य अशोककृष्णामधीस्या धर्मज्ञा कविदानामधि कलावतीनामधीयायाः सर्वमस्या वसुमतिगोत्रोधस्य सारङ्गमानामधीस्या धर्मज्ञा वीरलक्ष्मीनामधीयायाः सर्वमस्या मेडिवालगोत्रोधस्य गोवर्धननामधीस्या धर्मज्ञा कलितानामधीयायाः सर्वमस्या विपर्लगोत्रोधस्य प्रशान्तानामधीस्या धर्मज्ञा अवदानामधीयायाः सर्वमस्या विपर्लगोत्रोधस्य प्रज्ञानामधीस्या धर्मज्ञा श्रीदानामधीयायाः सर्वमस्या विपर्लगोत्रोधस्य पवित्रनामधीस्या धर्मज्ञा अर्पितानामधीयायाः सर्वमस्या देशलगोत्रोधस्य कृष्णतानामधीस्या धर्मज्ञा श्रीदानामधीयायाः सर्वमस्या शनकुलगोत्रोधस्य पूर्णचन्द्रनामधीस्या धर्मज्ञा श्रीदानामधीयायाः सर्वमस्या मलबालगोत्रोधि विजयलक्ष्मीनामधीयवि भगवानगोत्रोधस्य गणपतिनामधीस्या धर्मज्ञा पद्मजानामधीयायाः सर्वमस्या आश्वसगोत्रोधस्य प्रकाशनामधीस्या धर्मज्ञा सुधानामधीयायाः सर्वमस्या परिवारगोत्रोधस्य बाबुनामधीस्या धर्मज्ञा सुजातानामधीयायाः सर्वमस्या रोहितगोत्रोधस्य शरच्चन्द्रनामधीस्या धर्मज्ञा हर्षितानामधीयायाः सर्वमस्या काश्यपगोत्रोधस्य प्रवीणकुमारनामधीस्या धर्मज्ञा स्वप्नानामधीयायाः सर्वमस्या पुत्रगोत्रोधस्य धनञ्जयनामधीस्या धर्मज्ञा स्मरणनामधीयायाः सर्वमस्या शतलगोत्रोधस्य वीरदेशभृत्यनारायणामधीस्या धर्मज्ञा वेङ्कटवानामधीयायाः सर्वमस्या जगदीश्वरगोत्रोधस्य सुधाकरनामधीस्या धर्मज्ञा गीतानामधीयायाः सर्वमस्या निर्मलगोत्रोधस्य वेङ्कटसागरनामधीस्या धर्मज्ञा भवानामधीयायाः सर्वमस्या वेदगोत्रोधस्य अभिषेकनामधीस्या धर्मज्ञा यशस्विनामधीयायाः सकुटुम्बस्य सात्वादिगोत्रोधस्य श्रीनिवासनामधीस्या धर्मज्ञा सन्ध्यानामधीयायाः सर्वमस्या हरितगोत्रोधस्य कुण्डलिनामधीस्या धर्मज्ञा उषाराणामधीयायाः सर्वमस्या आत्रेयगोत्रोधस्य राजनशर्मनामधीस्या धर्मज्ञा भवानीनामधीयायाः सर्वमस्या गोविन्दमहर्षिगोत्रोधस्य समयनामधीस्या धर्मज्ञा सुधाराणामधीयायाः सर्वमस्या चेरुलगोत्रोधस्य राकेशनामधीस्या धर्मज्ञा सुधानामधीयायाः सर्वमस्या परिवारगोत्रोधि वीरलक्ष्मीनामधीयवि परिवारगोत्रोधि वैष्णवीनामधीयवि परिवारगोत्रोधस्य चेतननामधीस्या कौशिकगोत्रोधस्य राजवर्धननामधीस्या धर्मज्ञा हैलावतीनामधीयायाः सर्वमस्या वसुमतिगोत्रोधस्य किरणकुमारनामधीस्या धर्मज्ञा कीर्तिनामधीयायाः सर्वमस्या गुरुविलगोत्रोधस्य मोहननामधीस्या धर्मज्ञा भवानामधीयायाः सर्वमस्या मोरकुलगोत्रोधस्य सत्यप्रकाशनामधीस्या धर्मज्ञा सरितानामधीयायाः सर्वमस्या श्रीवत्सगोत्रोधस्य गोपालशर्मनामधीस्या सर्वमस्या बुद्धगोत्रोधस्य भूपालनामधीस्या धर्मज्ञा सुनितानामधीयायाः सर्वमस्या श्रीवत्सगोत्रोधि सीतालक्ष्मीनामधीयवि सर्वमस्या हरितगोत्रोधस्य रामोपदुर्गशर्मनामधीस्या धर्मज्ञा ललितानामधीयायाः सर्वमस्या क्षेमस्थैर्य धैर्य आयुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विधा फलपुरुषार्थं श्री भवानी शंकर स्वामीदेवरा अनुग्रह प्रासादित्यर्थं श्री विरूपाक्ष स्वामीदेवरा अनुग्रह प्रासादित्यर्थं श्री भवानी शंकर स्वामीदेवरा दृश्य श्री भवानी शंकर स्वामीदेवरा प्रीत्यर्थं लघुन्यासपूर्वक रुद्रवाराभिषेकं च करिष्ये तदलकर्षाराधनं करिष्ये कलशं गन्धपुष्पाञ्जलिं यस्या तदस्यं हे विष्णुकण्ठे रुद्रसमाश्रितः मूले रत्नस्थितो ब्रह्मा मध्ये महात्मनात्मराः मोक्षोद्धारकाः सर्वे सप्तद्वीपाः सुन्दराः ऋग्वेदोऽथ यजुर्वेदः सामवेदोऽथर्वणः अङ्गैः सहिताः सर्वे कलशां समाश्रिताः ॐ आकलशे शुभामि पवित्रे परिहस्यते उक्ते यज्ञेषु वर्तते आभोवानि पुंसकं विश्वाभूतान्यापः प्राणापानापः प्रशवाकापो नमामो भगवान् सम्राणापो विराटावस्करालाभश्चन्दावस्याभो श्रियोदेवस्याभो योगस्यावसत्यमावस्तरा देवता आपो भोर्भवस्वराभो गङ्गेर्युमेतेन गौरावधस्त्रे धर्मरे सिन्धुकावेर् युजवेस्कन्धरनिन्द्रो आयान्तो श्री भवान् शङ्करस्वामी श्री विरूपाक्षस्वामी अभिषेचनार्थं दुर्लक्षेकारकाः प्रचोदकेन पूजां द्रव्याणि सम्प्रोक्ष्य आत्मानन्द सम्प्रोक्ष्य अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मै पुण्डरीकाक्षं समाख्याभ्यन्तरश्रुतिः आरोग्यविघ्नेकरधमाप्यर्थं श्रीमहागणाधिपते प्रार्थनं करिष्ये ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराय ब्रह्मणां ब्रह्मणस्परमानश्रुण्वन्नोतिभिस्त्रीरसादनं सयुज्यलेन सविशासजन्मना सौत्रैर्भागं भरतेधनाटुभिः देवानायः पितरमाविवासरश्रद्धामनाः ब्रह्मणस्पतिं श्रीमहागणाधिपतये नमः प्रार्थनमस्कारान् समर्पयामि।
ओम अथात्मानं शिवात्मानं श्रीरूपं ध्यानेन शुद्धस्फटिकसङ्काशं प्रणीतं पञ्चवक्रं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशाग्रेणं नागं यज्ञोपवीतं नागाभरणभूषितं याज्ञशर्मोत्तरेकं कमण्डलवक्षसूत्रधरमभयवरकरं शूलहस्तं जलन्तं कपिलजटिकं शिखामुद्योजनारणं वृषस्कन्धसमारूढमादेहाग्रान्नम् अमृतेन ब्रह्मष्टं दिव्यभोगसमृतं दिक्तेवलासमायुक्तं सुराशरणमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययं सर्वव्यापकमीशानभृतं वै विश्वरूपिणम् अथात्मदेवतास्थापनेषु प्रजनय ब्रह्माविष्टरो पादयोर्विश्वस्तिष्ठरो हस्तयो हरस्तिष्ठरो बाह्वरेन्द्रस्तिष्ठरो जठरे अग्निस्तिष्ठरो हृदये शिवस्तिष्ठरो कण्ठे वधवस्तिष्ठन्तो वक्रे सरस्वतीष्ठरो नासिकयोर्वायुस्तिष्ठरो नैनयशृङ्गारज्योतिष्ठेतां कर्णयोरश्वतिष्ठेतां दलादेवतास्तिष्ठन्तो मूर्ध्न्यानित्यास्तिष्ठन्तो शिरसिमहादेवस्तिष्ठरो शिखायां भावदेवस्तिष्ठरो पृष्ठे विनाग्निष्ठरो प्रपश्योतिष्ठरो पार्श्वयश्वाचन्द्रोस्थिरां प्रबलवायुस्तिष्ठरो तदोपिज्वालामाला प्रजुरास्तिष्ठन्तो सर्वेष्वङ्गे सर्वादेवता यथास्थानं तिष्ठन्तो मां रक्षन्तु मम कुटुम्बकं रक्षन्तु मम यजमानकं रक्षन्तु समस्तभक्तान् रक्षन्तु ॐ अग्निर्मे वाजिष्ठितः वाहृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि वायुर्मे प्राणे हृदः प्राणो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि स्थितः चक्षुर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थितः मनो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे स्थिताः श्रोत्रकं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आपो मे वेदसि स्थिताः वेदो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पृथिवी मे शरीरे स्थिता शरीरकं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसि स्थिताः लोमानि हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि इन्द्रो मे परे स्थितः फलकं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि स्थितः मूर्धा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ईशानो मे मन्यो स्थितः मन्युर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आत्मा आत्मनि स्थितः आत्मा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पुनर्व आत्मा पुनरायुरागादो पुनः प्राणः पुनरापो रमागादो वैश्वानरो रश्मिभिर्मार्गानः अन्तस्तिष्ठत्वस्य गोपाः एवं यथा लिङ्गमङ्गानुकृत्य देवम् आत्मान्तिमत्याराधयेत् आराधितो मनुष्येष्टं शुद्धेर्देवासुरादिभिः आराधय भक्त्यात्मां मार्गहात्महेश्वरः स्वामिनः सर्वजगन्नाथयावत् पूजाधारकं तावत् त्वम्प्रीभावेरलिङ्गेऽस्मिन् नलिङ्गरो आवाहितो भव स्थापितो भव संहितो भव समृद्धो भव अवगण्डितो भव प्रसीद ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकविभवन्धनामृत्योर्मोक्षेयमापदानादो श्रीविरूपाक्षस्वामिने नमः रत्नसिंहासनमुपयामि सत्यो जातं प्रवद्या सत्यो जाताय वै नमो नमः पादयोः पाद्यं समर्पयामि भवे भवेनाद्भवे भवस्मान् हस्तयोः अर्घ्यं समर्पयामि भवोद्भवाय नमः मुखे आचमनीयं समर्पयामि वामदेवाय नमः स्नानं शम्भवे नमः ॐ आरोहिष्ठामयो भुवस्तान ऊर्जेर्नादना महेरणाय चक्षसे योगशिवरमोदहस्तस्य भावय देहः सतीविमातरः कस्मारङ्गमावो यस्य क्षयारजन्मथ आपो जलयथानः श्रीविरूपाक्षस्वामिने नमः वामदेवाय नमः स्नानं समर्पयामि ज्येष्ठाय नमः वस्त्रं समर्पयामि श्रेष्ठाय नमः उपवीतं समर्पयामि रुद्राय नमः भस्मविलेपनं समर्पयामि रुद्राय नमः भस्मविलेपनं समर्पयामि कालाय नमः गन्धं समर्पयामि कलविकरणाय नमः अक्षरान् समर्पयामि बलविकरणाय नमः विरद्रान् समर्पयामि पुष्पं समर्पयामि बलाय नमः धूमाघ्रापयामि बलप्रबोधनाय नमः श्रीविरूपाक्षस्वामिने नमः दीपं दर्शयामि सर्वभूतरमणाय नमः नैवेद्यम् गायत्र्यार्भिः प्रोक्ष्य अनन्तसत्येन प्रशिञ्चामि नमस्तोमतोवस्त्रमधे श्रीविरूपाक्षस्वामिने नमः ततस्थाय निवेदनं समर्पयामि मध्ये मध्ये पानीयं समर्पयामि मनोन्मनाय नमः ताम्बूलार्थे अक्षरान् समर्पयामि मङ्गलनीराजनम् ॐ अघोरेभ्यो घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यः
नमस्ते सर्वरूपेभ्यः श्रीविरूपाक्षस्वामिने नमः नीराजं दर्शयामि नीराजानन्तरम् आगमनीयं समर्पयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव श्री विरूपाक्षस्वामी नमः ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्मा शिवो मे अस्तु सदाशिवों सुवर्णदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि आत्मप्रदक्षिणनमस्कारां समर्पयामि भवन् देवं तर्पयामि शर्वं देवं तर्पयामि ईशानं देवं तर्पयामि पशुरं देवं तर्पयामि रुद्रं देवं तर्पयामि उग्रं देवं तर्पयामि धीमं देवं तर्पयामि महान्तं देवं तर्पयामि भवस्य देवस्य वक्यं तर्पयामि शर्वस्य देवस्य तर्पयामि पशुदेवस्य वक्यं तर्पयामि रुद्रस्य देवस्य वक्यं तर्पयामि उग्रस्य देवस्य वक्यं तर्पयामि भीमस्य देवस्य वक्यं तर्पयामि महातो देवस्य वक्यं तर्पयामि ओम घोरेभ्यो घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते स्तोत्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्मा शिवो मे अस्तु सदाशिवों ओम आशास्ते यजमानोऽसौ आयुराशास्ते सुप्रजास्तमाशास्ते प्रजापरस्यामाशास्ते उत्तरान्ते यस्यामाशास्ते भोजोः विष्करणमाशास्ते दिव्यं धामाशास्ते विश्वं प्रजामाशास्ते यदनेन हविषाशास्ते तदस्यादद्यात् तस्मै देवानादन्तां तरक्तिर्देवो देवेभ्यो अनदे एवक्येरमानुषा विष्कञ्च वीरञ्च उभयजनोद्यामा पृथिवी अकुम्भस्माराम् एकगर्भामस्येदञ्च नमो देवेभ्यः उत्तरदर्शनीश्वराय नमः शिवनिर्वाह्यं विदृत्या ह्रां नमः शिवाय ह्रीं नमः शिवायै अथ पञ्चामृतस्नानम् ॐ आप्यायस्व समेजते विश्वरस्वमवश्नयम् भवाराजस्य सङ्कटे श्री विरूपाक्षस्वामिने नमः क्षीरेण स्नपयामि ओम आपोहिष्ठामयो भवस्तान ऊर्जेन धातना महेरणाय चक्षुषे योगश्चितमोरहस्तस्य भागय देहः विशदीर्यमानरः तस्मारङ्गमामभो यस्य क्षयाय जलवथा आपो जनयथा जनः ओम तदिग्रावणोकादशं विष्णोरश्वस्य नायनः सुरभिनो मुखाकरत्नः आयुंसिदानिदलो श्रीविरूपाक्षस्वामिने नमः दध्नास्नपयामि ओम आपोहिष्ठामयोगवस्थान ऊर्जेन्द्रादना महेरणाय चक्षुषे योगशिवनमोदहस्तस्य भागय देहः वृषदीर्घमानरः तस्मारङ्गमामभो यस्य क्षयाय जन्मथा आपो जनयथा जनः ओम शुक्रवसिद्ध्योजनसिदेजोषिदेवो वस्तविदोत्पुनात्तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः श्रीविरूपाक्षस्वामिने नमः आज्येन स्नपयामि ओम आपोहिष्ठामयो भवस्तान ऊर्जेन धाजना महेरणाय चक्षुषे योगशिवनमोदहस्तस्य भागय देहः विशदीर्घमानरः तस्मारङ्गमामभो यस्य क्षयाय जन्मथा आपो जनयथा जनः ओम मधुरादारदाजते मधुक्षरं सिन्धवः माघ्रेण सन्तोषधी मधुरक्तमुदोषधि मधुमत्पाप्तिरकुम्रजः मधुद्योगस्करः पिरा मधुमानो वनस्पतिर्मधुमागुन्नस्तु सूर्यः माध्वीर्गावो भवन्तः यन्मधुनो मधुक्यं परं मन्नाद्यं वीर्यं तेनाहं मधुनो मधुक्येन परमेनान्नाद्येन वीर्येन परमोऽहं नादो मधुक्योऽसानि श्रीविरूपाक्षस्वामिने नमः मधुना स्नपयामि ओम आपोहिष्ठामयो भवस्तान ऊर्जेन धाजना महेरणाय चक्षुषे योगशिवनमोदहस्तस्य भागय देहः वृषदीर्घमानरः तस्मारङ्गमामभो यस्य क्षयाय जन्मथा आपो जनयथा जनः ओम
स्वादुप्रवस्पदिव्याय जन्मने स्वादरिद्राय सोवे जनाम्ने स्वादरविद्राय वरणाय वायवे बृहस्पतये मधुमाकुं अराभ्यः श्रीविरूपाक्षस्वामिने नमः शर्करया स्मरामि ॐ आभोहिष्ठामयोगवस्थानपूर्जेतनानां महेरणाय चक्षुषे योगश्चरमोरहस्तस्य भारय देहनः वृषदीर्घमानरः तस्मानन्दमामो यस्य क्षया रजन्मथा आपो जनयथा जनः ओम या फरणीर्या अफला पुष्पायाश्च पुष्पिनीः बृहस्पति प्रसूतास्तानो मुञ्चन्तं हवः मासि मासदुष्टाव्यवयन्ति मासि मास्यरिग्राह्या वृक्यन्ते मासि मास्येव वीर्यं ददति मासा प्रतिष्ठित्य उपरिष्ठान् मासां पृष्ठाव्यवयन्ति तस्मादुपरिष्ठादोषधय फलं गृह्णन्ति श्रीविरूपाक्षस्वामिने नमः फलोदकेन स्नपयामि ओम गन्धर्वारान्तुनाथदशानित्यपुष्टाङ्गरीषिणीं ईश्वरीं सर्वभूतानां तामिहो वह्वये श्रियं श्रीविरूपाक्षस्वामिने नमः गन्धोदकेन स्नपयामि अक्षतोरकम् ओम आयनेते वरानमे दूर्वारोहं पुष्पिनीः पदाष्टकुण्डलीकानि समुद्रस्य गृहायिमे श्रीविरूपाक्षस्वामिने नमः अक्षतोरकेन स्नपयामि ओम योपां पुष्पं वेद पुष्पवान् प्रजावान् वृषभान् भवति चन्द्रमावान् पुष्पं पुष्पवान् प्रजावान् वृषभान् भवति श्रीविरूपाक्षस्वामिने नमः पुष्पोदकेन स्नपयामि ओम मानस्तोके जनयेमानायुषिमानो गोषुमामश्वेशरीरिषः वीरान् मानोत्तमाविदर्भेर्हविष्मं दोनमसा विधेवते त्रिजायुषं जवरग्ने कश्यपस्य त्रिजायुषं यद्देवानां त्रिजायुषं तन्मे अस्तु त्रिजायुषं श्रीविरूपाक्षस्वामिने नमः भस्मोदकेन स्नपयामि बिल्वोरकम् ओम मानो महान्तवरमानोर्भकं मानोक्षन्तवरमानोक्षिणं मानोदेशजम्मोरमानं प्रजामानस्तर्वोरुत्तरीषः श्रीविरूपाक्षस्वामिने नमः बिल्वोरकेन स्नपयामि रुद्राक्षतोरकम् ओम प्रजम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवबन्धनात् मृत्योर्मुक्षे यमासनात् श्रीविरूपाक्षस्वामिने नमः रुद्राक्षतोरकेन स्नपयामि ओम तत्सुवर्णकं हिरण्यमभवतु तत्सुवर्णस्य हिरण्यस्य जन्म य एवं सुवर्णस्य हिरण्यस्य जन्म वेद सुवर्ण आत्मना भवति श्रीविरूपाक्षस्वामिने नमः सुवर्णोदकेन स्नपयामि अधमलाभगणस्नानम् ओम आभोहिष्ठामयोगवस्थानपूर्जेतनाजना महेरणाय चक्षुषे योगश्रतमोरहस्तस्य भारय देहनः वृषदीर्घमानरः तस्मारङ्गमामभो यस्य क्षयाय जन्मथा आपो जनयथा जनः हिरण्यवर्णासुजह्मावगायासुजातः कश्यपोयास्मिन्नः अग्नीया गर्भं दधरे विरूपास्ताः पश्यद्वस्यो नाभवन्तो या सर्वं राजावर्णो यादिमध्ये सत्यां हृदे अपश्यञ्जनानाम् अधुश्चदश्चतुर्योजास्तामगास्ताः पश्यद्वस्यो नाभवन्तो याधां देवादिरिगण्वन्ति भक्षय्या अन्तरिक्षे प्रभुधा भवन्ति याः पृथिवीं पयसोऽन्तर्य शुक्रास्ताः पश्यद्वस्यो नाभवन्तो शिवेन मा चक्षुषा पश्यदापश्यवया अनुगोपस्पृशतत्पदन्मे तद्भागम् अग्नेगुं रक्षुषतो उदे गोमयिवच्चोपलमो जोडिधत्ता श्रीविरूपाक्षस्वामिने नमः मलादकर्षस्नानं समर्पयामि अस्य श्रीरुद्राध्याय कृष्णमहामन्त्रस्याः अघोरऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसामादित्यः परमपुरुषः स एष देवरुद्रो देवता
अग्निष्टगायाम् एकत्राभिषेचने नियोगः एका गायत्री छन्दः तिस्रानुष्टुभः तिस्रः पङ्कजः सप्तानुष्टुभः द्वेगत्यौ परमेष्टि ऋषिः श्री सांब सदाशिव प्रसादितयर्थे जपे विनियोगः ओम अग्निहोत्राग्ने कृष्णाभ्यां नमः परशुरामासाग्ने दत्तनेभ्यां नमः चातुर्मास्याग्ने मध्यमाभ्यां नमः ओम निरोधवसन्धाग्ने अनामिकाभ्यां नमः ज्योतिष्ठोमाग्ने कनिष्ठिकाभ्यां नमः ओम सर्वगर्भाग्ने कदलगर्भष्टाभ्यां नमः अग्निहोत्राग्ने हृदयाय नमः दर्शुरामासाग्ने शशि स्वाहं चातुर्मास्याग्ने शिखायै वज्रो ओम निरोधवसन्धाग्ने कवचाय ओम ज्योतिष्ठोमाग्ने नेत्रत्रयाय ओम सर्वगर्भाग्ने स्नाय भडो भूर्भुवस्वरोजि बन्धाभ्याम् आपादानभस्तां दभमत् ब्रह्माणमाविष्कृत्योतिष्पाणिकलिङ्गमो विदधत्पूर्णेन्दुवान् मामृतैः अस्तोकालदमेकमीशमशं रुद्राणाकान् जगन् ज्ञाये दीप्तिसिद्धये द्रवदं विप्रोभिञ्चेच्छिरम् ब्रह्माण्डव्याप्तदेहा भसरहिमजाभासमानभुलिङ्गैः कण्ठीकालः प्रवर्ताः कलशशिखराश्चण्डकोदण्डहस्ताः प्रक्ष्यारुद्राक्षमाला सुरलितवशशाम्भवामूर्तिभेदाः रुद्राश्रीरुद्रसूक्तः प्रकटितविभवानः प्रयच्छन्तु सौख्यम् ओम संचमे वजष्टमे प्रजंचमे कामष्टमे कामष्टमे सौमरसष्टमे भद्रंचमे श्रेयष्टमे वस्यष्टमे यशष्टमे भगष्टमे द्रविणंचमे यन्ताजमे दत्ताजमे क्षेमष्टमे धृष्टमे विष्णंचमे महष्टमे संविष्टमे ज्ञापंचमे सोष्टमे प्रसोष्टमे सीरंचमे रजष्टमर्दंचमे ऋतंचमे यक्षंचमे नामयच्छमे दीवाष्टमे दीर्घायत्वंचमे नमित्रंचमे भयंचमे दुगंचमे श्रीरंचमे घोषाचमे सुतंचमे ओम शांति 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 श्री विरूपाक्षस्वामी नमः ध्यायामि सत्यो जातं प्रपद्य सत्यो जाताय वै नमो नमः पादयोः पाद्यं समर्पयामि भवे भवेनादि भवे भवस्वान् हस्तयोः अर्घ्यं समर्पयामि भवोद्भवाय नमः मुखे आचमनीयं समर्पयामि वामदेवाय नमः स्नानं शम्भवे नमः ओम नमो भगवते रुद्राय ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यव उदोदेशवे नमः नमस्ते अस्मन्वदेवाभ्यामुदे नमः या देहि शिवनमा शिवं बभोवदे धनो शिवाचरुव्यायातवदयानो रुद्रवया या ते रुद्रशिवातनोरघोरापावकाशिनी तया नस्तनवासन्तमया कृष्णकाभिराकशीः या विषं गिरिशन्तहस्ते विभर्ष्यस्तवे शिवाङ्गिरिध्वजां कुर्वाहिपुंसेः पुरुषं जगतो शिवे नमजसात्मा गिरिशाक्षावदांसि यथा नस्तर्वविज्जगतयक्ष्मकं सुमनासदो अध्यभवजदधिभग्ना प्रथमो दैव्योऽभिषको अहीकृष्ट सर्वान् जम्भयन् सर्वाश्चयाधान्यः असौ यस्ताम्रो अरुण उदवभ्रस्तु मङ्गलः ये क्षेमाकं रुद्राभितो चक्षुश्रिताः सहस्रशो वैश्रावं हेडईमहे असौ यो वसत्पदनीलग्रीवो विलोहितः उदैनं गोपादशन्दरशन्दरहार्यः उदैनं विश्वाभूतानि सदृष्टो मृणयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय वीरुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्चधन्वनस्पमुभयोरात्मयोस्यां याश्च देहस्तैषवः पराकाठगतोपमा अपरत्यधनस्तकं सहस्राक्षशलेषुले गृहेयशल्यानां मुखा शिवो नः सुमनाभवा इत्यन्धरः कवर्तिनो विशर्योपाणवागं मुदा तस्येषव आपुरस्य निषङ्गतिः याते हेतुर्मे दृष्टवहस्ते बभोवदेधनोः तयास्मान् विश्वरस्तमयक्ष्मया परिभुजा नमस्ते अस्माय धायानादताय धृष्टवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिदेधन्वनो हेतिरस्मान्वनक्तविश्वरः अथो यदिषदिस्तवारे अस्मन्निधेयम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ओम नमो हिरण्यवाहवे सेनान्ये निशान्तवदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः
पदये नमो नमस्तस्मिन् जनाय तुषीमदेवधीनां पदये नमो नमो बद्धुषाय विव्याधनेन्नानां पदये नमो नमो हरिकेशायोपवीतिने पुष्टानां पदये नमो नमो भवस्य हेत्ये जगतां पदये नमो नमो रुद्राय ददामिने क्षेत्राणां पदये नमो नमः सूरायाहंयायमनानां पदये नमो नमो रोहिताय स्पदये वृक्षाणां पदये नमो नमो मन्त्रिणे राजये वृक्षाणां पदये नमो नमो भुवन्तये वारवस्पदायोषधीनां पदये नमो नमः उच्चैर्घोषाय क्रन्दय देवतीनां पदये नमो नमः कृत्स्नदीताय धावदेहत्मनां पदये नमः ओम नमस्तः मामाय व्याधिनीनां पदये नमो नमः भगवाय शङ्किने स्तेनानां पदये नमो नमो निशङ्किन शुधिपते तस्कराणां पदये नमो नमो वञ्चले परिवञ्चले स्तायूनां पदये नमो नमो निचेतने परिचरायारण्यानां पदये नमो नमः स्पृहाविक्षोभिभागं सद्योमुष्करां नमो नमो सिमर्जोनक्कं जरभृजः प्रकण्डानां पदये नमो नमः श्रीशिने गिरिशराय कुलुञ्चानां पदये नमो नमः ईशमध्योधनभाविभ्यश्च वो नमो नमः आतन्तानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वर्भ्यो रागभ्यश्च वो नमो नमस्तिष्ठभ्योधावभ्यश्च वो नमो नमः सभाभ्यस्तभावभ्यश्च वो नमो नमो अश्वेभ्योऽष्टभ्यश्च वो नमः ओम नमः याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उपगणाभ्यस्त्रिंहरीभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सवलिभ्यश्च वो नमो नमो प्रातेभ्यो प्रातवलिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महभ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो भ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः शत्रुभ्यस्सङ्ग्रहेतुभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुण्यिष्टेभ्यो निशारेभ्यश्च वो नमो नमः ईशुभ्यो धन्वगुभ्यश्च वो नमो नमो बृहजुभ्यश्वरिभ्यश्च वो नमो नमः श्राभ्यश्वरिभ्यश्च वो नमः ओम नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कवर्तिने च व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिवविष्टाय च नमो वीरहृष्टमादये शुभते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्रियाय च प्रथमाय च नमः आशनेशाजिराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्ध्याय च नमः स्कन्याय च नमः स्तोरस्याय च दीप्याय च ओम नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रकल्पाय च नमो जिघन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रधर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वल्याय च खल्याय च नमः श्लोक्याय च वसाल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च ओम नमः आशुषेनाय च शरथाय च नमः शूराय च विन्धते च नमो वर्पिने च वरूधने च नमो बिल्बिने च कवचने च नमः श्रुताय च श्रुतसेनाय च ओम नमो दुन्दुभ्याय च हर्याय च नमो धृष्णवे च प्रापुरुषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिने केशुधिमते च नमस्तेक्ष्मेषणे च निधने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च वत्स्याय च नमः काट्याय च नीत्याय च नमः सूद्याय च सरस्याय च नमो नाभ्याय च वैशन्ताय च ओम नमः कोप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च वत्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तवाय च ओम नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्ते च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च ओम नमस्तेभ्याय च कूल्याय च नमः भार्याय च भार्याय च नमः प्रकरणाय चोत्तरणाय च नमः आधार्याय च लाभ्याय च नमः शिष्याय च भेद्याय च नमः स्त्रिहत्याय च प्रवाह्याय च ओम नमः इर्ण्याय च प्रवत्याय च नमः किगुंशिलाय च क्षयनाय च नमः कवर्तने च पुरस्करे च नमो गोष्ठ्याय च गृह्याय च नमः स्थल्प्याय च देह्याय च नमः काट्याय च हवरेष्ठाय च नमो
हृदय्यारजनेश्यार नमः पावं सत्यारजस्यारज नमः शुष्यारज हरित्यारज नमो भोग्यारजोरत्यारज ओम नमः ऊर्व्यारज सोर्व्यारज नमः पर्व्यारज वर्णहृत्यारज नमो गहुरमानायजाभिघ्नतेज नमः आक्षिजतेज प्रक्षिजतेज नमः वह्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीरकेभ्यो नमो विजन्मत्येभ्यो नमः आनगहतेभ्यो नमः आमीवत्येभ्यः ओम क्रांते अंधसस्पदे दरिद्रण्डीरलोहिना येषां पुरुषाणाम् येषां पशूनां माभेर्मा रोमो येषां किञ्चनामदो यातेऽत्र शिवा नमो शिवा विश्वाः भेषजे शिवा रुद्रस्य भेषजे न जानामि जीवसे इमाकं रुद्राय तपसे कवर्तिने क्षयत्वीराय प्रभरामहे मतिं यथा नश्यवसद्विपदे चतुष्पदे विश्वं पुष्पं ग्रामे अस्मिन्नागरं मृडानो द्वौतनो मैस्मृति क्षयत्वीराय नमसा विधेमरे यक्षञ्जयोश्चमदराय विधातरस्य वरवरुद्भप्रणीतौ मानो महान्तमलभानो अर्भकन्मानक्षन्तमलभानोक्षिणम् मानवधेः पितरं प्रियामानस्तनवो रुद्ररीशः तनयेमान आदिशमानो घोषमानोश्वे श्रीशः वीरां मानवरुद्रवा विलोपधेरविश्वं धर्मसाविधेमरे आराप्ते गोघ्नमुदपोरुषघ्ने क्षयत्वीराय नमस्मेरेऽस्तु रक्षा च नो अदजरेव प्रोक्यथा च नश्यर्व यच्छद्विवरुहाः स्तुहि श्रुतङ्कर्परवैद्यवानं मृगन्नभेममुपहत्तुमुग्रम् रुणादिर्देरुद्रस्तवानो अनियन्ते अस्मदेवं तुसेनाः वर्णो रुद्रस्य हेतुरगणकवरत्केशस्थितवज्रघायोः अवस्थिरा अघवध्यस्मश्रमेभ्यस्तोकाय तनयाय मृणया नीरुष्टमशिवरमशिवमस्वना भवा परमे वृक्षायुधं निधाय कृत्यं वसानः आद्रकनाभं विद्धतागैः विकृतविलोहि नमस्ते अस्तु भगवः यास्ते सहस्रं हेरयोजमस्मन्निवन्दराः सहस्रान् सहस्रधा बाहवोऽस्तु हेरजः तासामीशानो भगवः पराचीनामुखारुधि सहस्रान् सहस्रशोजे रुद्राभिहोम्याम् एषाकुंहस्त्रयोजने धन्वानमसि अस्मिन्नहत्यर्णवेयन्तरिक्षे भवाधि नीलग्रीवाश्रिकण्ठाः शर्वाधः क्षमाजराः नीलग्रीवाश्रिकण्ठारकं रुद्रापश्रिताः ये वृक्षेषु तस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कवर्तिनः ये अन्येषु विविध्यन्ति पात्रेषु विपदो जनामो ये पथाम्बतिरक्षय ऐलभृतायद्विधः ये तीर्थारिप्रजरं मृगामन्दो शङ्किनः य एकावन्दश्चभो यापुंसश्चरुषा रुद्रामिरस्थिने सहस्रयोजने धन्वानमसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये निर्येषामन्नं पादो वर्षविषवस्तेभ्यो रजत्वाद्येर्दशप्रतीशीर्दशोतीशीर्षोऽब्धुरास्तेभ्यो नमस्ते नमोरयन्दरेयं विष्णो यष्टनोपेशरं भोजं भेदधामि ओम प्रजम्भं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिभवं धनान् मृत्योर्मुक्षेयमाप्ताद् यो रुद्रो अग्नौ यो अप्सुर औषधीषु यो रुद्रो विश्वाभवनः विदेशतस्मै रुद्राय नमो अस्तु ये ते सहस्रमयिनं पाशावृत्यो वप्याय हन्तमे तां यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा प्राणानां निरन्धिरद्रोमाविशान्तकः तेनान्येनाज्ञाय स्वा नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो अग्ना विष्णु देवाधन्वान्विरः युम्नैर्वाणे विरागणम् आविष्टमे प्रथमष्टमे प्रजदष्टमे प्रथिष्टमे धीरिष्टमे कृतष्टमे सरष्टमे शोकष्टमे श्रावष्टमे सृष्टमे ज्योतिष्टमे स्वष्टमे प्राणष्टमे पानः चमे व्याष्टमे हृष्टमे विपन्तम आधीनष्टमे वाक्तमे मनष्टमे चक्षुष्टमे श्रोत्रन्तमे चक्षुष्टमे वरञ्चम ओजष्टमे सहष्टम आयुष्टमे विराजम आत्मातमे नवुष्टमे शर्वतमे वर्वतमे इंगातमे स्थानतमे परोगुंधतमे शरीरान्तमे येष्टन्तम आधिपत्यन्तमे वन्युष्टमे भामष्टमे वष्टमे भष्टमे देवातमे महिमातमे परिमातमे प्रतिमातमे वक्ष्ण्यातमे द्वाभुजातमे वृद्धन्तमे वृद्धिष्टमे सत्यन्तमे श्रद्धातमे विगच्छा मेधनन्तमे मृधष्टमे द्विष्टमे क्रीडातमे मोदष्टमे जातन्तमे दृश्यमानन्तमे सोक्तन्तमे श्रुतन्तमे वित्तन्तमे वेद्यन्तमे भूतन्तमे भविष्यत्यमे सुगन्तमे सुमथन्तमर्धन्तमर्धिष्टमे भक्तन्तमे कप्तिष्टमे मदिष्टमे सुमदिष्टमे ओम शञ्चमे मयष्टमे प्रजन्तमे कामष्टमे कामष्टमे सोमरहष्टमे भक्तन्तमे श्रेयष्टमे वस्यष्टमे विहष्टमे भगष्टमे द्रगनन्तमे इन्दातमे धत्तातमे क्षेमष्टमे
धृतिष्टमे विश्वञ्च नेमहस्तमे संयुक्तमे ज्ञात्रञ्चमे सूष्टमे प्रसोष्टमे सीरञ्चमे रजष्टमदञ्चमे मृतञ्चमे यक्ष्वञ्चमे नामयच्चमे देवावश्चमे दीर्घायुत्वञ्चमे नमित्वञ्चमे भयञ्चमे सुगन्धमे श्रीरञ्चमे शोषाचमे सुदनञ्चमे ओम ऊर्जमे सौन्दराजमे वजस्तमे रथस्तमे धृतञ्चमे मृधुतमे सिद्धिष्टमे समेधिष्टमे वृषिष्टमे वृष्टिष्टमे जैत्रञ्चमे औभ्यत्यञ्चमे रजिष्टमे राजष्टमे पुष्टञ्चमे पुष्टिष्टमे विभुजा मे प्रभुजमे भोजमे भूयष्टमे पूर्णञ्चमे पुरदरञ्चमे क्षिष्टमे भोजवाष्टमे रञ्चमे क्षष्टमे व्रीहयष्टमे यवाष्टमे मासाष्टमे दिनाष्टमे रुद्राष्टमे खड्गाष्टमे गोधूमाष्टमे मसुराष्टमे प्रियङ्गाष्टमे नवष्टमे श्यामकाष्टमे नीवाराष्टमे ओम अस्माकमे वृत्तिकानमे गजष्टमे पर्वराष्टमे शिखराष्टमे वनस्पतयष्टमे हिरण्यञ्जमे इष्टमे सीसन्तमे कृष्णमे श्यामञ्चमे लोहञ्चमे कृष्णमावष्टमे वीरुधष्टमे ओषधयष्टमे कृष्णवत्स्यञ्च मे कृष्णवत्स्यञ्चमे ग्राम्याष्टमे वृषभारण्याश्च यज्ञेन कर्तन्ताम् वित्तञ्चमे वित्तिष्टमे भूतञ्चमे भूतिष्टमे वसुजमे वसुष्टमे कर्मजमे षट्टिष्टमे अर्धष्टमे एवष्टमे इदिष्टमे कनिष्टमे अग्निष्टमे इन्द्रष्टमे सोमष्टमे इन्द्रष्टमे सर्गाटमे इन्द्रष्टमे सरस्वती इन्द्रष्टमे गोषाटमे इन्द्रष्टमे बृहस्पतिष्टमे इन्द्रष्टमे मित्रष्टमे इन्द्रष्टमे वरुणष्टमे इन्द्रष्टमे कृष्णाजा इन्द्रष्टमे धाराटमे इन्द्रष्टमे विष्णुष्टमे इन्द्रष्टमे श्रोतमे इन्द्रष्टमे वरुणष्टमे इन्द्रष्टमे विश्वेजमे देवा इन्द्रष्टमे पृथिवीतमे इन्द्रष्टमे अन्तरिक्षन्तमे इन्द्रष्टमे द्यूष्टमे इन्द्रष्टमे द्विषष्टमे इन्द्रष्टमे गोर्धाटमे इन्द्रष्टमे प्रजावरष्टमे इन्द्रष्टमे ओम अकंधष्टमे अश्विष्टमे राभ्यष्टमे धिवदिष्टमे पावंहष्टमेन्द्रयामष्टमे ऐन्द्रवाजवष्टमे मैत्रावरुणष्टमे प्रस्थानष्टमे हित्वष्टमे मन्धेशम आग्रजवष्टमे वैश्वरेवष्टमे धर्वष्टमे वैश्वानरष्टमग्रहाश्च मेरिग्राह्याष्टमे इन्द्राग्नष्टमे वैश्वरेवष्टमे मत्पदेयाष्टमे माहेन्द्रष्टमे आदित्यष्टमे सावित्रष्टमे सारस्वरष्टमे पौष्णष्टमे पात्नीवदष्टमे हारयोजनष्टमे ओम इदमष्टमे वरिष्टमे वेदिष्टमे दुष्टियाष्टमे तृतष्टमे नवधाष्टमे ग्रावाष्टमे सर्वष्टमे परमाष्टमे धिषणेतमे द्रोणकलहष्टमे वायव्यातमे पूतभृच्चमाधवनीयष्टमे आग्नेयीर्ध्वञ्चमे हृद्धानञ्चमे गृहाष्टमे सरष्टमे पुरोडानाष्टमे पजराष्टमे बृहदष्टमे सगाकारष्टमे ओम अग्निष्टमे गर्भष्टमे कष्टमे सूर्यष्टमे प्राणष्टमे मेघष्टमे पृथिवी जमे जनिष्टमे जनिष्टमे द्यौष्टमे चत्वरि रङ्गवयो दिशष्टमे यज्ञेनकल्पं कामष्टमे सामकमे स्तोमष्टमे दीक्षाजमे तपष्टमपष्टमे वदञ्चमे होरात्रयोर्वृष्ट्या बृहत्पदं धरेजमे यज्ञेनकल्पेताम् ओम धर्माष्टमे वत्साष्टमे प्रजष्टमे प्रजवीजमे दित्यवाष्टमे दित्योहीजमे पञ्चाष्टमे पञ्चावीजमे त्रिवत्सष्टमे त्रिवत्साष्टमे तुर्यवाष्टमे तुर्योहीजमे पष्ठवाष्टमे पष्ठौहीजमे उक्षाष्टमे वशाटवधष्टा मे वेहज्जमे रत्वाष्टमे धेनुष्टम आयुर्यज्ञेनकल्पतां रामो यज्ञेनकल्पतां वामो यज्ञेनकल्पतां यानो यज्ञेनकल्पतां चक्षुर्यज्ञेनकल्पतां कृष्णोत्पं यज्ञेनकल्पतां मनो यज्ञेनकल्पतां वाक् यज्ञेनकल्पताम् आत्मा यज्ञेनकल्पतां यज्ञो यज्ञेनकल्पताम् ओम एकादमे दशमे पञ्चदमे सप्तदमे नवदमे एकादशदमे त्रयोदशदमे पञ्चदशदमे सप्तदशदमे नवदशदमे एकविंशतिष्टमे त्रयोविंशतिष्टमे पञ्चविंशतिष्टमे सप्तविंशतिष्टमे नवविंशतिष्टमे एकत्रिंशत्तमे त्रयस्त्रिंशच्च नेत्रस्पष्टमे षोडशमे द्वादशतमे षोडशतमे विंशतिष्टमे चतुर्विंशतिष्टमे अष्टाविंशतिष्टमे द्वात्रिंशत्तमे चतुर्विंशतिष्टमे चत्वारिंशत्तमे चतुष्चत्वारिंशत्तमे अष्टाचत्वारिंशत्तमे राजष्टप्रथमष्ट बीजष्टकृतस्तुभष्टमूर्ध्वाजष्टमीयस्यां ओम इडादेवहोर्वनरुयज्ञनीर्बृहस्पतिर्धारणानुजं श्रीषद्विश्वे देवास्तोक्तलाटः प्रतिमाजन्मामाहिंसेर्मधुमनुष्ये मधुवक्ष्या विमधुवदिष्या विमधुमतीं देवेभ्यो वायुज्ञाजं विश्रोजेन्यां मनुष्येभ्यस्तम्मा देवां शोभायै विगतोरवनन्दो ओम शान्तिः शान्तिः ओम तत्संयोनावृणीमहे गावं यज्ञाय गावं यज्ञवर्णे दैवी स्वस्तिरस्मरः स्वस्तिर्भारुषेभ्यः गोर्धन्तिगार्भेणयं शन्नो अस्तुत्विपदे शञ्जवस्पदे ॐ शान्तिः शान्तिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद सभोमं विश्वदावृत्ता अत्यधिष्ठदशाङ्गुलं पुरुषदेवेदं सर्वं यद्भोगं यच्च भव्यं उदामृतत्वस्येषाणः यजन्तेनादिरोहणि एतावानस्य महिमा
अदोक्ष्यायागश्चपूर्धः पादोऽस्य विश्वाभूतानि विवादस्यार्कं दिवि विवादोद्भवनैपुरुषः पादोऽस्येहाभवात्मनः ततो विश्वं व्यक्रामदो साशनाशनेऽभि तस्मात् विराजजायत विराजोऽधिपुरुषः प्रजातोऽप्यरिस्यः पश्चात्तो विमतो यः यत्पुरुषेण हविषः देवायज्ञवदन्दरा वसन्तोऽस्यासीराज्यम् ग्रीष्मयुद्धश्रद्धभिः सप्तास्यासन्परिधयः त्रिसप्तसमिधः कृताः देवायज्ञन्तर्मानाः अबद्धं पुरुषं पशुं यज्ञं परेषु प्रोक्षन्तो पुरुषं जातवक्रतः तेन देवाय यन्ता साध्यानुषयश्चये तस्मात् यज्ञात् सर्वहुतः सम्भृतं पुरुषराज्यं पशोगुष्टागुश्चक्रेवायव्यानो आरण्यां ग्राम्याश्चये तस्मात् यज्ञात् सर्वहुतः प्रजस्तावायज्ञे छन्दापं श्रीक्रिये तस्मादो तेजस्तस्मादजायता तस्मादस्मादायन्ता एकेजो भजातः गावो हरिक्रिये तस्मादो तस्माज्जातायामयः यत्पुरुषं यदधुः तदिधाने कल्पयन् मोहन्यस्य गोबाहो रागोरुपादाक्षीरे ब्राह्मणोऽस्य भवासीत् बाहुराजन्यः कृतः वैश्यः पद्भ्यागं शौद्रो अजायत चन्द्रमामनसो जातः चक्षुः सूर्यो अजायत मुखाग्निश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यामासीदन्तरिक्षं शीर्ष्णोऽभ्यो सर्ववर्तना पद्भ्यां लोकतिशश्रोकारासो तथा लोकागं अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तपस्तुवारे सर्वाणि रूपाणि विशत्यधीनः नामानि कृत्वाभिरतं यदास्ते धाता पुरस्ताभ्यवदाजहार शक्रः प्रविद्वान् दशरस्रः तमेवं विद्वान् अमृतैर्भवति नान्यः पन्थाय नायविद्यते यज्ञेन यज्ञमेयन्तदेवाः तानि धर्माणि प्रथमान्याभन् ते हनाकं महिमानः सृजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यस्तम्भोरः पृथिव्यैकसाच्च विश्वकर्मणस्तमवत्तराभि तस्य पश्चाद्विधद्रूपमेति तत्पुरुषस्य विश्वमानाभग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमतः परस्तात् तमेवं विद्वान् अमृतैः भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चर्यगर्भे अमृतः अजायमानो बहुधा विनायते तस्य धीराः प्रजान् दयोनिम् मरीचीनां परमेच्छन्ति वेदसः यो देवेभ्यः आरभते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो राजाय ब्राह्मणे ऋतं ब्राह्मं जनयन्तः देवाग्रैरब्रवन् यस्दैवं ब्राह्मणो विद्यात् तस्य देवासनपदे ईश्वरे लक्ष्मीश्वस्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनिषाण अहं मनिषाण सर्वं मनिषाण तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञवदये दैवी स्वस्तिरस्तुरः स्वस्तिर्मानुषेभ्यः गोत्मन्त्यनादिभेषजम् चन्द्रो अस्तुत्पदे शञ्चतुष्पदे ॐ शान्तिः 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 ॐ हिरण्यवर्णां हरणीं सुवर्णजलस्फुटां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां महावः जातवेदो लक्ष्मीमनर्गामिनीं यस्यां हिरण्यं विन्देयं यामश्वं पुरुषाणहम् अश्वपूर्वां प्रथमभ्यां हस्तिनाथः प्रबोधिनीं श्रियं देवीं वक्मये श्रीर्मा देवी हृदां यां हिरण्यप्राकारां मार्गाञ्जलन्तीं तृप्तां दर्पयन्तीं पद्मेश्वरां पद्मवर्णां नाम्यो वक्मये श्रियं चन्द्रां प्रभासां दिशसाग्रन्तीं श्रियं लोके देवविष्टाधारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्वेणश्किलां ब्राह्मणे आदित्यवर्णे तमसोऽधिजातो वनस्पतिस्तववृक्षोऽधबिम्बः तस्य फलादिकवधान्तमायान्तरायाश्रमाख्या लक्ष्मीः उपैधुमां देवसगः कीर्तिश्रवणासः प्रादुर्भूतोऽस्ति राष्ट्रेऽस्मिन् कीर्तिवर्धन् धरामि शुद्धिवासाबलां ज्येष्ठा लक्ष्मीर्नाभयाम्यहम् अभूतिवसवृद्धिं च सर्वान्निर्जनमेकहारो गन्धद्वारान्तराधर्षाख्योष्टां करीश्रीम् ईश्वरीकं सर्वभूतानां तामिहोपस्वये श्रियं मनसः काममाकोदिम्बाच सत्यमशीमहि पशूनाकं रोगमन्दस्य वै श्रीश्रियतामुनिधः कर्तमेन प्रजाभूतामयि सम्भवकर्तमः श्रियं वासय मे गृहे मातरं पद्ममावणीम् आपस्वजन्तसिद्धान्तिकेतवसमे गृहे निजदेवीं मातरं श्रियं वासय मे गृहे पुष्करणीं मुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आत्मायः किरणीं यष्टिं विग्रहां पद्मालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां महावः जातवेदो लक्ष्मीमनर्गामिनीं यस्यां हिरण्यं प्रबोधं गावो दास्योष्णान् विन्देयं पुरुषाणहम् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ
जातवेन सेनसुनवामसोपमनाति यतोनिनः देवेनः सनः पलाशशरदुर्गान् विश्वानावेव सिन्धुं दलितात्यग्निः तामग्निवर्णां तपसां ज्वलन्तीं वैरोधनीन्दरमभरिषजुष्टां दुर्गां देवीं शरणमहं प्रवत्ये सुतरसितरसे नमः अग्ने त्वं पारयामव्यो अस्मान् स्वस्तिभिरतु दुर्गाणि विश्वा पूष्टपृथिवीरभवानवल्लीभवा भोगायतनयाय हिन्योः विश्वारणो दुर्गः जानवेरस्तिन्धुं ननावानि वृतानि वर्षि अग्ने अत्यवन्नमसागरानोऽस्माकं दोध्यविदानूनां प्रजनायुधकं सह मानमुग्रमग्निकुं हुवेम परमात् सभस्थादो सनः पारुषदु दुर्गाणि विश्वाक्षामद्देवो अधिदलितात्यग्निः प्रत्नोषिकमीड्यो अध्वरेष धनाच्चहो दानव्यस्तदत्सि स्वाञ्चाग्ने गर्वं विप्रयस्वास्मभ्यञ्चसौभगमायस्वा गोभिर्यष्टमेयर्षिक्तं तवेन्द्रविष्णोरणधञ्जनैव नागस्य वृष्टमभिदन्वसानो वैष्णवीं लोकयमानयन्ताम् साध्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ यस्ते मन्यो विधद्वज्रसायकसः ओजः पुष्यति विश्वनानुषभो साख्यावरासमार्यन्तया युजा सहस्रदेह सहसा सहस्रदा मन्युरिन्द्रो मन्युरेवासदेवो मन्युरहोदावरुणो जातवेदाः मन्युं विषद्विरदेवानुषेयाः पाहिनो मन्योतपसादरोषाः अभीः मन्योतपहस्तवीयां तपसा युजावेदेहि शत्रोनो अमित्रः वृत्रः विश्वामसौर्याभरात्पन्नः त्वमिहमन्योऽभिभूत्योजास्वयम्भूर्भानोऽभिमादिशाः विश्वजनिस्तहरिस्तः वामस्मास्मोजात्प्रदनासुधेहि अभागस्तन्नवरेवस्मिरवक्रत्वादविधस्यप्रियः तन्नामन्यो अक्रतुर्जिहीराहं स्वातनोर्बलदेयाजमैः अयं ते अस्मे गर्वाङ्कुटीशीरस्तमुने विश्वधायः मन्यो वज्रिर्नभिमावावत्सहनावरस्यो मृतवोऽध्यावेः अभिप्रेरक्षिरतो भवामेधा वृत्वानि रङ्घनाभूरि जोहोऽपिदेधरणं मद्भो अग्रभुभाववांशप्रथमाभिभावान् कयामन्यो सरषमादृन्दो हर्षमानासोऽङ्घ्रशितामरुत्तः दिग्मेशराजिषा संशिशानाभिप्रियं दुरलोऽग्निरूपाः अग्निर्मन्योऽग्निशिरस्कहस्तेनामिरस्कहुरिभूतयेधि हत्वा इहत्कोऽन्विभजस्वरेरपोजोग्मादोऽग्निरुधोदस्वा सहस्रमन्यो अभिमानिमस्मे रुजन्मृणं प्राणुरं प्रेहितोरो उग्रं देवायो नन्वानुरुद्धे वशीवशन्नयसनेकयत्वम् एको बहु नामसि मन्यवेलितो विषं युधये संशजाधि अकृत्तरुत्वया युजावयं युवन्तं घोषं विरजाय गृह्महे विजयशकृन्द्रादिवानवग्रहोस्माकं अनियोधिवाभवेह प्रियं ते नाम सहुरे गणेमसि विद्वादमुत्संयदा बभूथा आभूत्यासहरा वज्रसायकसहो विभृश्य विरोधोत्तरं रक्तानो मन्यो सह मेध्ये महाधनस्य पुरोहोरसंसृजि संसृष्टं धनभयं समागतमस्मभ्यं दत्तां नरणश्रमनियो धियं दधानाहृदयेषुत्रवः पराजिरासो अपरणयन्तां धन्वनाकाधन्वनाकिञ्चये धन्वनातीव्रास्तमलो रयेम धनुश्चित्रोरवकामङ्कणो धन्वनास्तवास्पतिशो रयेम आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत्प्रचोदयात् ॐ भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्पृष्टवागुंसस्तनूभिः यशेम देवहि मञ्जुरायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ शन्नो मित्रश्यं नमः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुर्नमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि कथं वदिष्यामि सत्यं वदिष्यामि तन्मामवदो तद्वक्तारमवदो अवतु माम् अवतवक्तारम् ॐ शान्तिः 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 ॐ नमो ब्रह्मणे नमो अस्मग्नये नमः पृथिव्यै नमः ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः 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 ॐ सन्त्वासिञ्चामि ईशा प्रजामायुद्धनं च ॐ शान्तिः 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 ॐ आभिर्गीर्भिर्यतो न पूर्णमाप्याये हरिवो वर्धमानः
विलास्तोत्रभ्यो महिगोत्रा रजासि भूयिष्ठभाजो अधरेस्याम ब्रह्म प्रापा विश्वतन्नो महासीद् ॐ शान्तिः शान्तिः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा तद्विषावहै ॐ शान्तिः शान्तिः हर नमः पार्वतीपतये हर हर महादेव भोलाशंकर भगवान की जगदम्बा महारानी की ओम आबोहिष्ठामयो भुवस्तान ऊर्जेन साधना महेरणाय चक्षुषे यो वश्यवतमोदहस्तस्य भारजदेहनः उषतीरिव मातरः तस्मारङ्गमामभो यस्य क्षयार्जुनवध आपो जनयथा जनः మా నీళ్ళు వద్దురండి మంత్రం బాగు తాగడం లేదు ఓం ఆబోహిష్టావయో భువస్థాన ఊర్జేన సాధన మహేరణాయ చక్షసే యో వశ్యవతమోదహస్తస్య భారయ దేహనః ఉషతీరివ మాతరः तस्मारङ्गमामभो यस्य क्षयारजन्मः आपो जनयथा जनः हिरण्यवर्णासुजयः पावकायासजातः कश्यपो यास्मिन्द्रः अग्नीया गर्भं दधने विरूपास्तान आवश्यग्वस्यो नाभवन्तु यासां देवाभिर्गृह्णन्ति दक्षय्या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं पयसोऽन्दन्ति शुक्रास्तान आवश्यग्वस्यो नाभवन्तु शिवेन वा चक्षुषा पश्यदावश्यवया तनवो वस्त्रजरुत्वजं मे सर्वागम् अग्नेगं रक्षुषतो हवेवो मयि वर्चो बलमोजो निधस्ता ओम पवमानस्तु वर्जनः पवित्रेण वजर्षनिः यः पोदास पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवोधिया पुनन्तु विश्व आयवः जातवेदः पवित्रवधु पवित्रेण पुनाहि मां शुक्रेण देवदीद्यतु अग्ने कृत्वा क्रतोगुं वृणो यत्ते पवित्रमर्चिषि अग्ने विरजमन्तरा ब्रह्मदेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन जा इदं ब्रह्म पुनीमहे वैश्वदेवे प्रतिदेव्यागादो यस्ये बह्वीस्तनवो वीतपृष्ठाः तयामलं दस्सधमाद्येषु वयग्गस्यामपतयोरयीनां वैश्वानरो रश्मिभिर्मा पुनादो मानः प्राणेने शिरोमयो भूः या वा पृथिवी पयसा पयोभिः कदावरे यज्ञिये मा पुनीतां बृहद्भिस्तविरस्त्रुभिः वरशिष्ठैर्देवमन्नभिः अग्ने रक्षैः पुनाहि वा येन देवा अपुनता येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संहृतगुमृतं सर्वगुं सभोजमश्नादि सर्वजं मादरिष्टना पावमानीर्यो अध्येति ऋषिभिः संहृतगुमृतं तस्मै सरस्वती दुहे क्षीरकं सर्पितमधोरकं पावमानी स्वस्त्ययनीः सुदुघाहि वयस्पतिः ऋषिभिः संहृतो रसः ब्राह्मणेषु मृतकं हितं पावमानीर्तिशन्तु नः इमं लोकमथो कामान् समर्थयन्तु नः देवैः समावृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः संहृतो रसः ब्राह्मणेषु मृतकं हितं येन देवाः पवित्रेण आत्मानं प्रदेशराः तेन सहस्रधारेण पावमान्यः पुरन्तव राजावत्यं पवित्रं शतोद्यावगं हिरण्मयं तेन ब्रह्मविदो वयं पूर्णं ब्रह्म प्रीमहे इन्द्रस्वनीति सह मा पुनादो सोमस्वस्यामरणस्वीक्ष्याः यमो राजा पुननाभिः पुनादु मा जातवेदा मूर्जयन्त्या पुनादो श्री विरूपाक्षस्वामिने नमः अमृताभिषेकोऽस्तु वामदेवाय नमः स्नानं समर्पयामि ज्येष्ठाय नमः वस्त्रं समर्पयामि वामदेवाय नमः श्री विरूपाक्षस्वामिने नमः ज्येष्ठाय नमः वस्त्रं समर्पयामि श्रेष्ठाय नमः उपवीतं समर्पयामि रुद्राय नमः भस्मविलेपनं समर्पयामि ॐ मानस्तोके तनये मान आयुषिमानो कोशमानो अश्वेशरीरिषः
वीरान्मानो रुद्रभावितावधेरहविष्णुं तो नमसा विधेमते त्रयायुषं जमरग्ने कश्यपस्य त्रयायुषं यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषं श्रीविरूपाक्षस्वामिने नमः भस्मविलेपनं समर्पयामि श्रीविरूपाक्षस्वामिने नमः कालाय नमः गन्धं समर्पयामि कालाय नमः गन्धं समर्पयामि ॐ गन्धद्वारान्तराधर्षणत्योष्टाङ्गरीषणीम् ईश्वरीकं सर्वभूतानां तमेव वह्वये श्रियम् श्रीविरूपाक्षस्वामिने नमः गन्धं समर्पयामि अप्सरस्त्वयो गन्धो गन्धर्वेषु जयत्यशः दैवो यो मानुषो गन्धस्तमा गन्धस्तरभिर्विशताम् श्रीविरूपाक्षस्वामिने नमः ॐ निधरपदये नमः ॐ त्रिदलं त्रिगुणाकारं त्रियत्पञ्चत्रिनायुधं त्रिजन्मपापसंहारम् एकविल्वं शिवात्मनम् त्रिशाखैर्विल्वपत्रैश्चार्चित्रैः गोपनैः शुभैः तव पूजां करिष्यामि एकविल्वं शिवात्मनम् काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकविल्वं शिवात्मनम् नन्द्यश्वकोटिदानानि अश्वमेधशतानि च कोटिकन्या महादानम् एकविल्वं शिवात्मनं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकविल्वं शिवात्मनम् अज्ञानेन कृतं पापं ज्ञानेनापि कृतं जयतो तत्सर्वं नाशमयादो एकविल्वं शिवात्मनम् श्रीविरूपाक्षस्वामिने नमः बिल्वदलं समर्पयामि तुलसी बिल्वनिर्गुण्डी जन्वीरामरकं तथा पञ्चबिल्वविधिख्यातमेकबिल्वं शिवार्पणम् ॐ निधरपदये नमः निधरपदान्तकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः जलाय नमः जललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति भारमन्त्रं पवित्रं श्रीविरूपाक्षस्वामिने नमः तिराक्षरां समर्पयामि ॐ नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यवरयेऽम्बिकावरय उमावरये पशुवरये नमो नमः श्रीविरूपाक्षस्वामिने नमः रुद्राक्षमालिकां समर्पयामि ॐ शिवाय नमः ॐ महेश्वराय नमः ॐ शम्भवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः ॐ कवर्तने नमः ॐ नीललोहिताय नमः ॐ शङ्कराय नमः ॐ शूरपाणवे नमः ॐ खट्वाङ्गिने नमः ॐ विष्णुवल्लभाय नमः ॐ श्रीविष्टाय नमः ॐ विकानाथाय नमः ॐ श्रीकण्ठाय नमः ॐ भक्तवत्सलाय नमः ॐ भवाय नमः ॐ शर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ श्रीकण्ठाय नमः ॐ शिवात्मयाय नमः ॐ उग्राय नमः ॐ कपालवे नमः ॐ कामालये नमः ॐ अन्धकासुरसूदनाय नमः ॐ गङ्गाधराय नमः ॐ ललाटाक्षाय नमः ॐ कालकालाय नमः ॐ कृपानिधये नमः ॐ भीमाय नमः ॐ परशुहस्ताय नमः ॐ मृगपालये नमः ॐ जटाधराय नमः ॐ कैलासवासने नमः ॐ कवचने नमः ॐ कठोराय नमः ॐ त्रिपुरान्तकाय नमः ॐ वृषाङ्गाय नमः ॐ वृषभारूढाय नमः ॐ भस्मोद्धूतविग्रहाय नमः ॐ सामप्रियाय नमः ॐ सर्वमयाय नमः ॐ त्रयीमूर्तये नमः रमणीश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्मने नमः ॐ सोमसूर्याग्निरोचनाय नमः ॐ हविषे नमः ॐ यज्ञमयाय नमः ॐ सोमाय नमः ॐ पञ्चवक्त्राय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय
भद्राय नमः ओम गणनाथाय नमः ओम प्रजापतये नमः ओम हिरण्यवेदसे नमः ओम दुर्धर्षाय नमः ओम गिरीशाय नमः ओम गिरीशाय नमः ओम अनघाय नमः ओम भुजंगभूषणाय नमः ओम खड्गाय नमः ओम गिरिधर्मणे नमः ओम गिरिप्रियाय नमः ओम कृत्यमाससे नमः ओम प्राणापये नमः ओम भगवते नमः ओम प्रमथाधिपाय नमः ओम मृत्युंजयाय नमः ओम सूक्ष्मतरवे नमः ओम जगज्ञापने नमः ओम जगद्गुरवे नमः ओम योगीशाय नमः ओम महासेनजनकाय नमः ओम चालविक्रमाय नमः ओम रुद्राय नमः ओम भूतपतये नमः ओम स्थानवे नमः ओम हैरुद्धियाय नमः ओम दिगंबराय नमः ओम अष्टमूर्तये नमः ओम अनेकात्मने नमः ओम सात्विकाय नमः ओम शुद्धविग्रहाय नमः ओम शाश्वताय नमः ओम खंडवर्षवे नमः ओम अजाय नमः ओम वासविमोचकाय नमः ओम रुणाय नमः ओम रघुपतये नमः ओम देवाय नमः ओम महादेवाय नमः ओम अव्ययाय नमः ओम हरये नमः ओम कोशदन्तभिरे नमः ओम अव्यक्ताय नमः ओम दक्षाधरहराय नमः ओम हराय नमः ओम भगनेत्रभिरे नमः ओम अव्यक्ताय नमः ओम सहस्राक्षाय नमः ओम सहस्रवदे नमः ओम वर्गपदाय नमः ओम अनन्ताय नमः ओम तारकाय नमः ओम परमेश्वराय नमः श्री विरूपाक्ष स्वामी नमः नानाविध अष्टोत्तरनामं समर्पयामि। बलाय नमः श्री विरूपाक्ष स्वामिने नमः धूपमाघ्रापयामि। बलप्रदाय नमः श्री विरूपाक्ष स्वामिने नमः। बलप्रदाय नमः श्री विरूपाक्ष स्वामिने नमः। दीपं दर्शयामि। सर्वभूतनाय नमः। नैवेद्यं